वन्दिताशेषवन्द्योरुवृन्दारकं चन्दनाचर्चितोदारपीनांसकम् इन्दिरा चञ्चलापाङ्गनीराजितं मन्दरोद्धारिवृत्तोद्भुजा भोगिनं प्रीणयामो वासुदेवं देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् सृष्टिसंहारलीलाविलासाततं पुष्टषाड्गुण्यसद्विग्रहोल्लासिनं दुष्टनिःशेषसंहारकमोद्यतं हृष्टपुष्टानुशिष्टप्रजासंश्रयं प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् उन्नतप्रार्थिताशेषसंसाधकं सन्नतालौकिकानन्दद श्रीपदं भिन्नकर्माशयप्राणिसम्प्रेरकं तन्न किन्नेति विद्वत्सुमीमांसितं प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् विप्रमुखैः सदा वेदवादोन्मुखैः सुप्रतापैक्षितीशेश्वरैश्चार्चितम् अप्रतोर्कोरुसंविद्गुणं निर्मलं सप्रकाशाजरानन्दरूपं परं प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् अत्ययो यस्य केनापि न क्वापि हि प्रत्ययो यद्गुणेषुत्तमानां पर सत्यसङ्कल्पये को वरेण्यो वशि मत्यनून्ये सदा वेदवादोदिता प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् पश्यतां दुःखसन्ताननिर्मूलनं दृश्यतां दृश्यतामित्यजेशाचितं नश्यतां दूरगं सर्वदाप्यात्मगं पश्यतां स्वेच्छया सज्जनेष्वागतं प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् अग्रजं यस्य सर्जाजमग्र्याकृतिं विग्रहो यस्य सर्वे गुणा एव हि उग्र आद्योऽपि यस्यात्मजाग्र्यात्मजा सद्गृहीतः सदा यः परं दैवतं प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् अच्युतो यो गुणैर्नित्यमेवाखिलैः प्रच्युतो शेषदोषैः सदा पूर्तित उच्यते सर्ववेदोरुवादैरज स्वर्चिते ब्रह्मरुद्रेन्द्रपूर्वैः सदा प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् हार्यते येन विश्वं सदा जादिकं वार्यते शेषदुःखं निजध्यायिनां पार्यते सर्वमन्यैर्नयत् पार्यते कार्यते चाखिलं सर्वभूतैः सदा प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् सर्वपापानि यत्संस्मृते सक्षयं सर्वदा यान्ति भक्त्या विशुद्धात्मना
शर्वगुर्वादिगिर्वाणसंस्थानधत् कुर्वते कर्म यत् प्रीतये सज्जन प्रीणयामो वासुदेवम् देवतामण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् अक्षयं कर्म यस्मिन् परे स्वर्पितं प्रक्षयं यान्ति दुःखानि यन्नामत अक्षरो योजरः सर्वदैवामृतः कुक्षिगं यस्य विश्वं सदा जादिकं प्रीणयामो वासुदेवम् देवतामण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् नन्दीतीर्थोरुसन्नामिनो नन्दिन सन्ददाना सदा नन्ददेवे मतिं मन्दहासारुणापाङ्गदत्तोन्नतिं वन्दिता शेषदेवादिवृन्दं सदा प्रीणयामो वासुदेवम् देवतामण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचितं 12 स्तोत्रेषु 8मं स्तोत्रं सम्पूर्णम्।